ओम. संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 16 चित्तभूमी निरोधेन भक्तिरहस्य वर्णन योगम. श्री गणेशाय नमः. दक्ष उवाच. धन्योऽहं कृतकृत्योऽहं कृतस्त्वद्य महामते त्वदाज्ञावशगः स्वामिन् गुप्तं ग्रन्थ करोमि ते. अधुना वद मे भक्तिं गणेशस्य तया परं भजिष्यामि विशेषेण सदा भक्तिपरायणः. मुद्गल उवाच. सांख्ययोगौ प्रजानाथ शृणुते कथयाम्यहं ताभ्यां युक्तस्ततो भक्तिं करिष्यसि परां मुदा. चित्तं पंचविधं प्रोक्तं पंचसंख्याविवर्जितं कुरु चिन्तामणौ लीनभावेन त्वं सुयोगतः. एतत् सांख्यं समाख्यातं गणेशाभेददायकं तेन योगी भवेत् सद्यः शान्तियुक्तो विशेषतः. पंचचिन्तोद्भवेषु त्वं भोगेष्वसि संस्थितः. बिम्बरूपेण तान् भुक्ष्व शान्त्या रससमन्वितः. चित्तेषु चित्तभूतेषु कर्मज्ञानादिकं भवेत्. तद्गणेशार्पणं सर्वं कुरु त्वं नित्यमादरात्. स्वधर्मसंस्थितं देहं चिन्तं शान्तिसमन्वितं कुरुष्व सततं दक्ष ब्रह्मभावपरायणः. अयं योगः समाख्यातः शास्त्रे वै सर्वसम्मतः. वेदेषु च पुराणेषु ब्रह्मभूयप्रदायकः. सांख्ययोगौ समाराध्य भजस्व गणनायकं योगाकारं समाध्याय तन्निष्ठस्तत्परायणः. शरणं गणनाथस्य गुणानां नित्यमादरात्. कीर्तं तस्य तद्वत्त्वं कुरुष्वैतद्रसैर्युतं. गणेशस्य च भावस्य विस्मृतिं मा कुरु प्रभो. गणेशपादजं मोहं धारयेः सत्यभावतः. साङ्गं गणेश्वरस्यैव कुरु सर्वं विशेषतः. गणेशान्नं परं श्रेष्ठं तस्मात् तन्निष्ठुको भव. गाणपत्यस्य मार्गस्य सेवनं कुरु सर्वदा. साक्षिरूपं गणेशानं ज्ञात्वा हृस्थं भजस्व च. गणेशान्नेव भिन्नोऽहं भावयस्व निरन्तरम्. एवं नवप्रकारैस्तं भजत्वं भक्तिसंयुतः. बाह्यान्तरं गणेशार्थं कुरु त्वं कर्मचादरात्. नवधा खण्डभावेन पूर्णभक्तो भविष्यसि. अथो चतुर्विधां भक्तिं कथयामि शृणुष्वतां. कायिकां वाचिकां पूर्णां मानसीं नित्यदा कुरु. तथा सांसर्गिकीं दक्ष तस्याच्चिह्नं वदाम्यहं. गणेशार्थं सदा देहश्रमं कुरु महामते. गणेशभावहीनां यां वाचं मा त्वं वदस्वतां. गणेशचिन्तनं तद्वद् गणेशे भावकस्य वा. गणेशभक्तियुक्तानां सङ्गतिं कुरु सर्वदा. एवं भजस्व भक्त्या त्वं भक्तराजो भविष्यसि. भक्तिः साद्विविधा दक्ष मानवैः क्रियते परा. पाखण्डसंयुता पूर्णा देवप्रीत्यर्थमेव वा. देहे विषयभोगार्थं भजनं सम्प्रवर्तते. पाखण्डिनां सदा दक्ष लोकमोहकरं परं. पाखण्डभजनस्यैव चिह्नं मुख्यं वदाम्यहं. तच्छृणु त्वं हितार्थाय लोकानां लोकतारक. सर्वाहंकारनिर्मुक्तः पाखण्डी दृश्यते जनैः.
जना मोहयुता येन भवन्ति भजनं यतः यत्र येषां रुचिर्दक्ष तादृशी यादृशी तादृशं तत्सदा करोति तत्र यत्नेन सर्वभावं प्रदर्शयन् येनैव विषयाणां च प्राप्तिः संजायते परा तादृशं भजनं तस्य परं भवति सर्वदा अथवा चैकनिष्ठा स भवति देव तत्परः स्वदेव भक्तान् सम्मोह्य भुङ्क्ते दृष्टोऽर्थलालसः स्वदेव भजने सक्ता जनः स्वल्पमतो बहु तेषां रुचिप्रमाणेन भवति भजनं यतः जनानां मोहदा भक्ति कथिता ते प्रजापते पाखण्डिभिः सदा पूर्णा सेव्यते सा रुचिप्रदा पाखण्डसंयुता नित्यं भक्तिं कुर्वन्ति शाश्वतीं चाण्डलास्ते मतः शास्त्रे देवानां दुःखदायकाः सत्यसङ्कल्पसिद्ध्या ते संयुतं देवमुत्तमं सङ्गृह्य भिक्षुकं दृष्टः कुर्वते प्रगामिनः अथा देवप्रियां भक्तिं शृणुष्व सुसमाहितः विचार्य हृदये भक्तिं कुरुते देवतुष्टये सदा देवपरो भूत्वा भजने नन्यमानसः लोकानां तत्र रुचिर्वा यरुचिः सदा कदा लोकानिन्दन्ति तं भक्तमूतमाश्च स्तुवन्ति वा ताननादृत्य देवस्य प्रीत्यर्थं भजते सदा स्वकीये हृदये सोऽपि विचार्य कुरुते सदा भक्तिं यां तां प्रजानाति देवस्तस्य हृदि स्थितः यदा देवस्य मार्गस्यापमानं वा यनादरं कुर्वन्ति तान् परित्यज्य तदा भजति सर्वदा लोकानां रुचिदं तस्य भजनं जायते कदा कदा तेषां विरुद्धं वा भक्त्या तद्देव तुष्टिदम् अनेन विविधा दक्ष भजस्व गणनायकं गाणपत्यो न सन्देहो भविष्यसि परात्परः पञ्चचित्तेषु यज्ञानं तद्विद्धि विषयात्मकं तत्र रुचिविहीनस्त्वं भजस्व गणनायकं सदा गणेश्वरे दक्ष रसोत्पत्तिः प्रजायते चित्तस्य नान्यभावेषु यस्य भक्तः स उच्यते एतद्भक्तिरहस्यं ते कथितं भक्तिदायकं समासेन भजस्वैव गणेशं ब्रह्मनायकम् इमं योगं नरो यस्तु शृणुयाश्रावयेत्परं योगिभ्यो वान्यजन्तुभ्यः स इप्सितमवाप्नुयात् नानेन सदृशं किञ्चित् द्योगदं शास्त्रसम्मतम् अस्य श्रवणमात्रेण ब्रह्मभूतो भवेन्नरः महापापोपपापेभ्यो मुच्यते पठनात् किल श्रवणादस्य योगस्यान्ते ब्रह्म प्राप्नुयात् परं पुत्रपौत्रादिसंयुक्तो धनधान्यसमन्वितः आरोग्यादिसमायुक्तो लभेदन्ते परं पदं सकामको लभेद् भोगान् पठनादस्य निश्चितम् अन्ते ब्रह्ममयो भावी श्रावन्नात्र संशयः योगगीतां पठेद्यस्तु निष्कामः शृणुयादथो सविघ्नहीनतां प्राप्य ब्रह्मभूतो भविष्यति योगगीतां पठेद्यस्तु स भवेत् शान्तिसंयुतः शृणुयाद् ब्रह्मभूतश्च ज्ञानवान् स्थितिसंयुतः कर्मनिष्ठैर्यं सेव्या तपोनिष्ठैः प्रजापते तत्सिद्धिसमायुक्तैः
गृहान्ते ब्रह्मचाप्यते नित्यं पठेदिमां गीतां स गणेशो धरातले दशनात् पावनो नॄणां सर्वसिद्धिप्रदायकः एककालं द्विकालं वा त्रिकालं यः पठेदिमां कृत्वा वश्यं गणेशानं स भवेत् सर्वदायकः शुक्लकृष्णचतुर्थ्योऽस्तु पीठदेतां नरोत्तमः स भुक्त्वा सकलान् भोगानन्ते ब्रह्म लभेत् परम् अथवा शुक्लजायां स चतुर्थ्यां भाद्रमाघयोः ज्येष्ठे माघे च कृष्णायां पठेदीप्सितमाप्नुयात् अथवा गणराजस्य तीर्थक्षेत्रादिके गतः पठेदीनां स्वभावेन स ईप्सितमवाप्नुयात् वेदशास्त्रेषु पुराणेषु यत्सारं समुदाहृतं योगगीतामयं तुभ्यं सर्वसिद्धिप्रदायकम् ओम तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थशास्त्रे चित्तभूमिनिरोधेन भक्तिरहस्यवर्णनयोगो नाम षोडशोऽध्यायः इति योगगीतासूपनिषत्सु सुगमासु द्वादशोऽध्यायः श्रीगजाननार्पणमस्तु। गीता श्लोकसंख्या 998।